भगवते रुद्राय। ॐ नम नमस्ते रुद्रमन्यभूतो दैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूवते तनुः शिवाचरव्याय तवतया नो रुद्रमृळया। या ते रुद्रः शिवा तनोरघोरा पापकाशिने तया नस्तनुभासिन्दमया गिरिजं ताभिशाकशीः। सहस्ते बिभर्ष्यस्तवे शिवां गिरित्रदां कुरु माहि ते पुरुषं जगतो शिवेन वचसा त्वा गिरिजाच्चावदामसि। एतानः सर्वमित्यगत यक्ष्मगुं सुमना असतो अध्यवोचतदिवक्ता प्रथमो दैव्याभिजगो अहेगुं च सर्वाञ्जं वयं सर्वासयातु धान्यः। अथ व्यस्ताम्रो अरुणौ तव मङ्गलः। एते मागुं रुद्राभितो दिक्षो स्वितास्रशो वैशाखं खेणजीमहे। असव्योऽवसर्पतिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुचे। अतो ये अस्य सत्त्वानो अन्तेभ्यो करं नमः। प्रमुञ्चन्वरसमुभयोरार्नियोर्झां याच्यते अस्त ईशवः पराता भगवो वपा।